नामाग्नये नमः। समुद्भव नामाग्नये मावाहयाम्यत्रागच्छत्। समुद्भव नामाग्नये आसनो नमः। समुद्भव नामाग्नये पादासनो नमः। समुद्भव नामाग्नये आर्यर्घ्यम स्वाहा। समुद्भव नामाग्नये आर्यगन्धो नमः। समुद्भव नामाग्नये आर्यपुष्पाणि वौषट्। समुद्भव नामाग्नये आर्यधूपाः स्वाहा। समुद्भव नामाग्नये आर्यदीपाः स्वाहा। समुद्भव नामाग्नये आर्यर्घ्यनविद्यम स्वाहा। ओम प्राणाय स्वाहा। ओम अपनाय स्वाहा। ओम व्यानाय स्वाहा। ओम उदनाय स्वाहा। ओम समनाय स्वाहा। क्रमको नमः। क्रमकार्थे माध्यमाचमनीयकं सुदाः। हस्ते पुष्पाञ्जलि गृहीत्वा बन्धनतुष्टमानसमति प्रेम बीजं प्रेमदं पूर्ण पूर्णकर प्रपूर्ण निखिलै सूर्येकवास शिवं सत्यं सत्यमया त्रिसत्यविभवं सत्यप्रिय सत्यदं ब्रह्मा विष्णुनुतं स्वकीय कृपया यज्ञपुरुष शिवं। ततः समुद्भव नामाग्नये करमाङ्गद्रुवा वदराक्षतपुष्पाणि वषट। ततः पुण्याः वाचन ओं स्वस्ति पुण्याहु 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 एवमस्तु विज्ञापया मुच्यतं गोब्राह्मणेभ्यः राज्ञाः प्रजान शान्तिर्भवतु। वत्ससगोत्रस्य यजुर्वेदान्तर्गतो कान्वशाकशाकिकदेशाध्ययने नारायण नामधेय कुमारस्य उपनयन कर्मारम्भ क्रियते। यद्यतदातारवार ग्रहण क्षेत्राणाम् अमृतयोगस्तु सर्वे नवग्रहाः सम्यक् रूपेण एकादशस्था फलदा भवन्तु। शुभं भवतु शुभं भवतु शुभं भवतु। मेखला रज्जु उपवीत तथा प्रश्नाजिनौ चोतरियं दण्डं कुशवटुद्वयं एतानं साधयते। ब्रह्मचर्य हेब ब्रह्मचार्य सानी ततः कुमार प्रियता ब्रह्मचार्य सानी ततः मानविकस्य आचार्य वास परिधानम इंद्राय बृहस्पतिवासः पर्यदधामृत तेन त्वा परिधायस्य दीर्घायत्वाय बलाय वर्चसे। ओम जैनेन्द्राय बृहस्पतिवासः पर्यदधामृत तेन त्वा परिधायस्य दीर्घायत्वाय बलाय वर्चसे। मानविकस्य कटिदेशे मेखला बन्धति यं दुर्गतं परिबाधमाना वर्णं पवितं पुनोति मोआगात् प्राणापानाभ्यां बलमादधाना सोषा देवी सुभग मेखलेय दियं दुर्गतं परिबाधमाना वर्णं पवितं पुनोति मोआगात् प्राणापानाभ्यां बलमादधाना सोषा देवी सुभगो मेखलेय। तदिमन सौश्रेया न भवति जायमान तं धीरांस कवय उर्णयन्ति साध्यमानस देवयन्तः। परम पवित्र बृहस्पतिर्यत्सहतं पुरोस्तात् आयुष्यमग्रं प्रतिमं च शुभ्रं। यज्ञोपवीतं बलमस्तु तेजः। এ বাপারা হাতটা ओं ततः मित्रश्चक्षुर्द्रं बलमयस्तेज स्थविर समिधम् अनाहनस्य वसनं जरातष्ट वाजन्यः वदैः। परापत देहायुचो आज्ञा धरन्तु दण्ड परापत देहायुचोधिभूम्यं तमहं पुनरापद आयुष ब्रह्मणे ब्रह्मसाय दक्षिणे स्कंद स्पृष्ट्वा वामस्कंदे स्थापयित्वा ततः तृष्णि कुशवटुदोयं मानविकस्य सूर्य दर्शन विधि सूर्य को नहीं देखिकी आणतु। आपभिष्टा मयोर्भुवस्थान ऊर्जो दधातु न मयीरणाय चक्षुषे जोवः शिवतमरस तस्य भाजयत अहनाः ऊषधरिव मातर तस्य अरुङ्गमङ्खयाय च आपोजनैति यथा जनाः। ओं ग्रीं हंसा शुचि सदव सुरन्तरिक्य नु सदपर सदव्यम सद दब्जा गोजा ऋतजा उद्रिजा ऋतं बृहा सूर्यनायं स्वाहा। ओम आपभिष्टा मयोर्भुवस्थानूर्ज्योतधातुना मयूरणाय चक्षुषे जीवो शिवतमरस तस्य भाजयते हनः उषत रिव मातर तस्य रङ्कमङ्खयाय च आपोजन इति यथाचना। कस्य हृदयाभिलम्बना ततः मानविकस्य मम व्रतते हृदयं दधामि मम चितमनुचितते अस्तु मम वाचमेकमना जिशस्य निजनक्त प्रजापति नयः। ओम मम व्रतते हृदयं दधामि मम चितमनुचितते अस्तु मम वाचमेकमना जुस्वस्य प्रजा प्रतिष्ठा निजनकतमय इति हृदयाभिलम्बना। मानविकस्य प्रश्नोत्तर नाम ओम दक्षिणोत्तर ब्रह्मासन प्रणीता कृत्वा पुण्याः वाचनो पुण्याहो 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 एवमस्तु विज्ञापयमुच्योतं गोब्राह्मणेभ्यः रज्ञाः प्रजान शान्तिर्भवतु वत्ससगोत्रस्य यजुर्वेदान्तर्गत कन्नो शाकशाकैकदेशाध्ययने नारायण देव शर्मण बटोः होम कर्मारंभ क्रियते यद्य तदतारवार ग्रहण क्षेत्राणाम् अमृत योगस्तु सर्वे नवग्रहाः सम्यक् रूपेण एकादशस्था फलदा भवन्तु। शुभं भवतु शुभं भवतु शुभं भवतु। ततः भूः स्वाहा इदमग्नये ओम भुवः स्वाहा इदं वायव्ये ओम सोः स्वाहा इदं सूर्याय ओम भूर्भुवस्व स्वाहा इदं अग्नि वायु सूर्यभ्यः ओं तर्णोऽग्ने वरुणस्य विद्वां देवस्य हेडे अवयशिशिष्टा जजिष्ठो वर्णितमसुषाना विश्वदेशाङ्गुषि प्रमुदमग्धस्म स्वाहा मिदमग्नि वरुणाभ्यां। ओं अग्ने बमा भयतिष्ठोपाविष्टो अवयकृन्न ब्रीमणिकं सवानेति स्वाहा मिदमग्नि वरुणाभ्यां। ओं आयासग्ने शनिषष्टिपाश सत्यमय शैन ब्रीमणिकं सवानेति स्वाहा मिदमग्नये। ओं जेते शतवरुणस्य जज्ञीय पाशर्विता तमान्ता तेभ्यमुञ्चन्तु मरुत सर्केभ्य स्वैदं वरुणाय विष्णवे देवेभ्य मरुतभ्य सर्केभ्यः उदुत्तम वरुणापास मस्पतमाधमभिमन्यङ्गु श्रथा यथा वय तव नागसस्याम स्वाहा। इदं वरुणाय पूर्वोक्तं विधिविशेषविशिष्टाय पुण्यतिथौ। वत्सस्य गोत्रस्य नारायण देव शर्मण बटोः उपनयन होम समये कर्म तथा ब्राह्मणाय सदक्षिणा दातमय नमस्कार। हिरण्यगर्भगर्भस्थं हेम बीज विभावसु अनंत पुण्य फलद मत शांति प्रयच्छ मे। ततः आचार्य मानविकस्य शिक्षयत्री ब्रह्मचर्यसी व असानी। ततः कर्म कुरु करवाणी। ତତଃ ମା ଦିବାସୁ ପୁପଥାଃ, ଦିବସରେ ଶୋଇବ ନାହିଁ, ହେଲା। ଇତି ଆଚାର୍ଯ୍ୟ ନ ସୋପା ବ୍ରହ୍ମଚାର୍ଯ୍ୟ ବାଚଂ ଯଚ୍ଛାମି। ତତଃ ସମିଦಂ ଦୋଇ ଆଦଧାନି ଆଦଧାନି। ତତଃ ସାବିତ୍ରୀ ପ୍ରଦାରମ୍ଭ। ତତଃ ଲଗ୍ନ ବିଶୁଦ୍ଧି। ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ବ୍ରାହ୍ମଣାୟ ଆସନ ଦଦାନି ଦଦସ୍ବ। ଓಂ ନମୋ ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ବ୍ରାହ୍ମଣାୟ ପାଦାସନ ଦଦାନି ଦଦସ୍ବ। ଓಂ ନମୋ ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ବ୍ରାହ୍ମଣାୟ ଅର୍ଘ୍ୟಂ ଦଦାନି ଦଦସ୍ବ। ଓಂ ନମୋ ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ବ୍ରାହ୍ମଣାୟ ହୃଦି ଗନ୍ଧଂ ଦଦାନି ଦଦସ୍ବ। ନମୋ ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ବ୍ରାହ୍ମଣାୟ ପୁଷ୍ପଂ ଦଦାନି ଦଦସ୍ବ। ଭଗବତ ବାସୁଦେବ ପ୍ରୀତୟେ ନାରାୟଣ ସ୍ୱରୂପ ଉପକଳ୍ପୟାମି ନମସ୍କାର। ନମୋ ଅନନ୍ତାୟ ସହସ୍ରମୂର୍ତ୍ତୟେ ସହସ୍ରପାଦାକ୍ଷି ଶିରୋରୁବାହବେ ସହସ୍ରନାମେ ପୁରୁଷାୟ ଶାଶ୍ୱତେ ସହସ୍ରକୋଟି ଯୁଗଧାରିଣେ ନମୋ ନମସ୍ତେ। ନମୋ ବ୍ରହ୍ମଣ୍ୟ ଦେବାୟ ଗୋ ବ୍ରହ୍ମଣ୍ୟ ହିତାୟ ଚ ଜଗଦ୍ଧିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ରଦ୍ୟେତ୍ୟାଦି ଏବଂ ପୂର୍ବୋକ୍ତଂ ରଦ୍ୟେତ୍ୟାଦିବं ପୂର୍ବୋକ୍ତଂ ବିଧି ବିଶେଷଣ ବିଶିଷ୍ଟାୟं ପୁଣ୍ୟାୟं ପୁଣ୍ୟତିଥौ वशिष्ठस्य गोत्रस्य ऋक् वेदान्तर्गत साकल्य शाखा शाखिक देशाध्ययने विष्णु प्रसाद धर शर्मण ब्राह्मणमर्चितं मम यजमानस्य वत्सस्य गोत्रस्य यजुर्वेदान्तर्गत कण्व शाखा शाखिक देशाध्ययने नारायण देव शर्मण बटो सावित्री प्रदारंभ समये लग्नादि सर्वदोष व्योपोहनार्थ पूर्वक ज्योतिष शास्त्रमिदं तिलकांचन गंधाद्यत अग्निदैवतं तुभ्यमहं संप्रदते। अन्य गर्भस्तम हेम बीज विभावसु अनंत पुण्य फलद मत शांति प्रयच्छ मे। ततः गणेश प्रार्थना। षडाक्षर वक्रतुण्ड मंत्रस्य प्रजापति ऋषि गायत्री छन्दः वक्रतुण्डोर्देवता वक्रतुण्ड पूजायां विनियोगाः। ओम वक्रतुण्डाय हुं करतलपुष्टाभ्यमस्त्राय फट एवं अंगन्यास ध्यानम्। ओम उद्यत्त दिनेश्वर रुचि निज हस्त पदमयी पाशाङ्कुशा भयवरान् दधतं गदास्य रक्ताम्बर सकल दुःखं हर त्रिनेत्र ध्याये प्रच्छन्नमखिला भरणाभिरामम। ओम वक्रतुण्डाय नमः। गणेश उपका ओम वक्रतुण्डाय मावाहयामि। वक्रतुण्डाय अत्रागच्छ। वक्रतुण्डाय आसन नमः। वक्रतुण्डाय पादासन नमः। वक्रतुण्डाय धूपः स्वाहा। वक्रतुण्डाय दीपः स्वाहा। नैवेद्य संस्कार। ଫୁଲ ପାଣି ତାକୁ ଦିଅନ୍ତୁ। वक्रतुण्डाय हुं। ओम वक्रतुण्डाय हुं। ओम वक्रतुण्डाय हुं। ଏ ଅମୃତ ଘଣ୍ଟି ବାଡ଼େଇ ଦିଅନ୍ତୁ ଆପଣ, ଘଣ୍ଟି ବାଡ଼େଇ ଦିଅନ୍ତୁ। ତୁଣ୍ଡାୟ ଏସ ଅମୃତ ନୈବେଦ୍ୟମ ସ୍ୱାହା। ଓମ୍ ପ୍ରାଣାୟ ସ୍ୱାହା, ଅପନାୟ ସ୍ୱାହା, ବ୍ୟାନାୟ ସ୍ୱାହା, ଉଦନାୟ ସ୍ୱାହା, ସମନାୟ ସ୍ୱାହା। କ୍ରମକୋ ନମଃ। କ୍ରମକାର୍ଥେ ମାଧ୍ୟମାଚମନୀୟକं ସଦା ହସ୍ତେ ପୁଷ୍ପାଞ୍ଜଳି ଗୃହୀତ୍वा ଓಂ ଦୁର୍ଦ୍ୟତ୍ତಂ ଦନ୍ତ ଖଣ୍ଡଂ ସକଳ ସୁରଗଣା। डम्बरेषु प्रचण्ड सिन्दूराकीर्णगण्डं प्रकटितविलसत् चारुचन्द्रीयखण्ड गण्ड स्थानन्तघण्टा स्मरहरतनय कुण्डली भूतशुण्ड विघ्नानां कालदण्डं प्रभवतु भवता भूतये वक्रतुण्डं। ओम वक्रतुण्डाय सकर्माङ्ग ध्रुवावदराख्यत पुष्पाणि 62। गणेश विघ्नेश गिरिजानन्दन प्रभो मम विघ्न निहत्यासु सर्वसिद्धिप्रदो भव, प्रदो भव। बड़ा विघ्नेश गिरिजानन्दन प्रभो मम विघ्न निहत्यासु सर्वसिद्धिप्रदो भव। वक्रतुण्डाय एष नारिकेळ बळि हुं फट स्वाहा। वक्रतुण्डाय एष नारिकेळ बळि हुं फट स्वाहा। ठ विष्णु ठ देव महेश्वर ठ ब्रह्मा ठ विष्णु ठ देव महेश्वर ठ ब्रह्मा ठ विष्णु ठ देव महेश्वर। तच्छर्वितुरेणं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवस्सुः तच्छर्वितुरेण्यं ओम भर्गो देवस्य धीमहि ओम धियो यो नः प्रचोदयात्। बसंतु पंचकं आसादयते काष्ठ पंचकं समित्रयं त्रयं पुनः काष्ठ पंचकं उदकं भस्मं पंचकं समित्रयं पुनः काष्ठपकं उदकं भस्म इत्यानं साधयते। प्रथम काष्ठपञ्चक होमाः। ओम अग्नि शुश्रुव श्रमं स्वाहा।